ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् वयम् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु शैशिकप्रकरणं पठन्तः स्मः। अस्य शैशिकप्रकरणस्य द्वितीयः पाठः अस्माकं क्रमे गतपाठः सम्पन्नः। तस्मिन् पाठे अस्माभिः सर्वादौ सूत्रं पठितं राष्ट्रावारपारात् खखौ इति। तत्र राष्ट्रशब्दात् पारावारशब्दात् च घप्रत्ययः भवति। तत्र जातादि अर्थे जाताद्यर्थे राष्ट्रे भवः अथवा राष्ट्रे जातादिः राष्ट्रियः पारावारे भवः एवं किल, अथवा तत्र जातः इति पारावारीणः इति अस्माभिः साधितं। तत्रैव वार्तिकं पठितम्। अवारपाराद् विगृहीतादपि विपरीतात् चेति वक्तव्यम्। अर्थात् तत्र अवारपार इति पृथक्कृत्यापि नाम अवारशब्दात् पारशब्दादपि तत्र प्रत्ययः अथवा विपरीतात् नाम पारशब्दः पूर्वम् अवारशब्दः परम् एवमपि खप्रत्ययः वक्तव्यः। अतः अवारीणः पारीणः पारावारीणः इत्यादीनि उदाहरणानि अपि सिद्ध्यन्ति। ततः परं तत्र नाम राष्ट्रावारपाराद् खखौ इति सूत्रादारभ्य तत्र टिल् प्रत्ययं यावत् अर्थात् विभाषापूर्वाणावराणाभ्याम् इत्यतः पूर्वं तत्र यैः प्रकृतिभिः प्रत्ययाः उक्ताः सन्ति तासां प्रकृतीनाम् अग्रे तत्र जातः इत्यादिभिः अर्थैः सह एकवाक्यतान् सम्पाद्य तत्र अस्माभिः अर्थाः विधेयाः नाम तेषु अर्थेषु प्रत्ययाः विधेयाः इति अपि ससिद्धान्तम् अस्माभिः तत्र पठितम्। ततः सूत्रं पठितं ग्रामाद्यखयुम् इति। नाम ग्रामशब्दात् तत्र यखयुं यप्रत्ययः खञ् प्रत्ययः च भवति। यप्रत्ययपक्षे ग्राम्यः खञ् प्रत्ययपक्षे च ग्रामीणः तत्र जातादिः इत्यस्मिन् अर्थे। ततः अस्माभिः सूत्रं पठितं कत्र्यादिभ्यो ढकञ् इति। कत्र्यादिगणे ये शब्दाः पठिताः वर्तन्ते ते शब्दाः दृष्टाः। पुनः तत्र पठितेभ्यः शब्देभ्यः ढकञ् प्रत्ययस्य विधानमपि अस्माभिः कृतं। ततः रूपं साधितं कात्रेयकः इति एकम्। तत्र कत्रि इत्यस्मात् शब्दात् ढकञ् सति आदिवृद्धिः ढकारस्य ए आदेशः। कात्रेय तत्र अक यतः ढकारात् परतः अकारः अस्ति अतः ढकारस्यैव ए आदेशः। नैव कात्रि एय अक भत्वात् इकारलोपः। कातृ एय अक कात्रेय अक तत्र पररूपे सति कात्रेयक इति रूपं साधनीयम् इति अस्माभिः विचारितं। परन्तु व्याख्यात्रा तत्र लोपोवयोर्वलि इत्यनेन यलोपः इति यदुक्तं तत्तु न सङ्गच्छते। यदि तथा उच्येत तर्हि कात्रेयकः इत्यस्मिन् रूपे यकारः एव न श्रूयेत। अतः तद्वचनम् अयुक्तम् इति अस्माभिः तत्र दृष्टम्। एतावान् विषयः तत्र पठितः। गतपाठस्य अन्ते च व्याख्यायाः पङ्क्तिः इत्थम् आसीत् कात्रेयक इति ढकञ् ढकारस्य ए आदेशः लोपो व्योर्वलि इति यलोपः इति। तत्र यलोपः न युज्यते इति तु प्रतिपादितमेव। एवञ्च इदम् आसीत् तत्र अस्माकं क्रमे तत्र शैशिकप्रकरणस्य
द्वितीयः पाठः अयम् आसीत्। इदानीं शैक्षिकप्रकरणस्यास्य तृतीयः पाठः आरब्धः भवति। तत्र कत्र्यादिभ्यो ढकै इति सूत्रस्थमेव यद् उदाहरणम् अग्रे प्रत्युदाहरणविचारश्च अग्रे यः विशिष्टः वर्तते तद् वयं द्रक्ष्यामः। तत्र कत्र्यादिभ्यः गणे कत्र्यादिगणे तत्र नगर इति शब्दः अपि पठितः अस्ति इति कृत्वा नगरी इति शब्दः अस्ति खलु। नगर इत्यपि अस्ति वा? कत्री उम्भी पुष्कर पुष्कर मोदन कुम्भी कुण्डी कुण्डिन नगरी माहिष्मती वर्मती कुख्या ग्राम इति नाम नगरी इति दृश्यते तत्र। परन्तु नगरी इति शब्दादपि नागरेयकः इति साधयितुं शक्यते खलु। नगर्यां जातादिः इत्यस्मिन् अर्थे नगरी इत्यस्मात् शब्दात् तत्र ढकै प्रत्ययः आदिवृत्तिः नागरी ढक एयादेशः नागरी एय यस्य चैत्यनेन ईलोपः नागर् एयक एयक ढकयः कक अपि अस्ति खलु। नागरेयक सुप्रत्ययः ततः सस्य ऋत्विसर्गे सति नागरेयकः इति रूपं तत्र भवति सिद्धम्। तत्र अग्रे कथयति व्याख्याता अनुवृत्तेरिति इति मूले पश्यन्तु ग्रामात् इत्यनुवृत्तेर्ग्रामेयकः इति। तत्र नाम ग्रामाद्यखयम् इत्यस्मात् सूत्रात् तत्र ग्रामात् इत्यस्य पदस्य अनुवृत्तिः भवति, अनुवर्तनम् अत्र लभ्यते। अतः प्रकृते तत्र ग्रामशब्दादपि अयं ढकै प्रत्ययः भवति। तर्हि ग्रामेयकः इति तत्र प्रयोगः सिद्धः भवति। ग्रामे जातः अथवा ग्रामे भवः तदेव कथयति व्याख्याता स्वरितत्वादिति भावः। नाम तत्र स्वरितत्वं वर्तते ग्रामात् इति शब्दस्य, अतः ततः अत्र तस्य आगमनं भवति इति। अतः तस्मादपि ढकै प्रत्ययः भवति इति अर्थः तत्र कथयति। तथा च ग्रामशब्दात् ढकञ्यपि लभ्यते इति अर्थः। अतः ग्रामशब्दात् ढकै प्रत्ययः अपि प्राप्यते इति। अतः ग्रामेयकः इति रूपमपि भवति इत्यर्थः। ततः एतावानेव विशेषः अस्मिन् सूत्रे वर्तते कत्र्यादिभ्यो ढकै इत्यत्र। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं भवति कुलकुक्षिग्रीवाभ्यश्वास्यलङ्कारेषु इति। तत्र सूत्रे द्वे पदे स्तः कुलकुक्षिग्रीवाभ्यः इति। पञ्चमी विभक्तेः बहुवचनान्तं तद् रूपं भवति। तदनन्तरं द्वितीयं पदं वर्तते श्वास्यलङ्कारेषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति इति। उभयत्रापि तत्र इतरेतरयोगद्वन्द्वः भवति एवं किल। नाम कुलञ्च कुक्षिश्च असिश्च नैव कुलञ्च तत्र कुक्षिश्च ग्रीवा च कुलकुक्षिग्रीवाः ताभ्यः कुलकुक्षिग्रीवाभ्यः एवं रीत्या तत्र पञ्चमी अस्ति इति स्पष्टतया अस्माभिः दृश्यते। अग्रे श्वास्यलङ्कारेषु श्वा च आस्यञ्च अलङ्कारश्च श्वास्यलङ्काराः तेषु श्वास्यलङ्कारेषु इति। नैव श्वा च असि च तथा मया दुष्टः विग्रहः कृतः। श्वा च असिश्च असि नाम खड्गविशेषः भवति खलु। श्वा च असिश्च अलङ्कारश्च श्वास्यलङ्काराः तेषु श्वास्यलङ्कारेषु इति। एवं किल। अतः प्रकृते
इदानीं सूत्रार्थः द्रष्टव्यः किं किम् अनुवर्तते इति चेत् कत्र्यादिभ्यो ढकै ततः ढकै अनुवर्तते शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्यादि सर्वं लभ्यते समीचीनम् अर्थः मूलेनोक्तः साक्षात् तत्र उदाहरणानि प्रदत्तानि व्याख्यात्र उच्यमानं वर्तते कुलाच्छुनि कुक्षेः असौ ग्रीवायाः अलङ्कारे ढकै इत्यर्थः नाम कुलशब्दात् ढकै प्रत्ययः शुनकार्थे अर्थात् स्वार्थे अथवा शून्यर्थे कुक्षिशब्दात् ढकै प्रत्ययः अस्यर्थे असिः नाम खड्गः ग्रीवाशब्दात् ढकै प्रत्ययः अलङ्कारार्थे अवगन्तव्यः तत्र भवः इत्यादिषु तत्र तद्धितार्थेषु गम्यमानेषु एवं किल अस्तु तर्हि तत्र उदाह्रियते किं प्रथमं अपि च प्रकृतसूत्रे तत्तच्छब्दस्य तत्तदर्थेन सह यथासङ्ख्यत्वेन सम्बन्धः यथासङ्ख्यमनुदेशः समानां यतोहि कुलादयः त्रयः वर्तन्ते श्वादयोऽपि त्रयः एव वर्तन्ते अतः कृत्वा ततश्च कौलेयकः श्वा इति उच्यते कोऽर्थः कुले जातादिः इति विग्रहः इति तत्र कुलशब्दात् तत् कुले जातादिः नाम तत्र भवः इति अथवा तत्र जातः इत्यादिषु अर्थेषु कुले इति सप्तम्यन्तात् तत्र ढकै प्रत्ययः कुलढकै आदिवृत्तिः कौलढक एयादेशः कौल एय अलोपः कौल एय कौलेय ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति कौलेयः इति नाम कस्यचित् कुले नाम अस्माकं कुलम् अथवा कुटुम्बं परिवारो वा वर्तते अस्माकं स्वस्य कुलस्य अयं शुनकः वर्तते अर्थात् तत्र अभिप्रायः कः अयं सामान्यः नाम यस्य कोऽपि अधिपतिः एव नास्ति तादृशः शुनकः नास्ति एषः अस्माकं कुले जातः वर्तते अत्रैव अस्य उत्पत्तिः जाता वर्तते इति नाम कश्चन स्वामी सः शुनकानां पालनं करोति तस्य गृहे शुनकाः भवन्ति अतः तत्रैव सः तेषु शुनकेषु उत्पन्नः बाहिकः शुनकः नास्ति इति अतः कौलेयकः इति रूपं तत्र सिद्धं भवति तर्हि कौलेयकः नाम कुले जातः यः शुनकः सः अस्तु ततः आम् इदानीं कुक्षिशब्दात् वयं अस्यर्थे पश्यामः तत्र अग्रे कथयति कौक्षेयकः असिरिति तत्र कथयति कुक्षौ कोशे भवः कुक्षौ अर्थात् कोशे भवः खड्गः किल तत्र कः भवति कौक्षेयकः इति ततः पूर्वं मूले अन्यदपि उक्तं वर्तते गत उदाहरणसन्दर्भे किं कौलोन्यः नाम अस्मिन् अर्थे एव ढकै यदि सः तत्र नाम कुले जातादिः इत्यस्मिन् अर्थे अथवा नाम शुनकार्थः तत्र यदि नास्ति तर्हि भिन्नः प्रत्ययः तत्र भविष्यति कुले जातादिः कश्चन भिन्नः नाम शुनकातिरिक्तः यथा बिडालः अस्ति सः अस्माकं कुले नाम कुलस्य सान्निध्ये एव उत्पन्नः तर्हि सः कौलः अथवा गोशावकः अस्ति तर्हि सः अपि कौलः एवं रीत्या अर्थभेदः अपि ज्ञातव्यः ढकै सति तु शुनकार्थ एव इत्यर्थः अतः तत्र अग्रे तत्र अस्तु वयम् अग्रिमं प्रयोगं आरब्धवन्तः स्मः कुक्षौ अर्थात् कोशे भवः खड्गः
इत्यर्थः। कोशः अर्थात् तस्य खड्गस्य आवरणं भवति खलु, तस्यापि कुक्षिः इति नामान्तरम्। उदरम् इत्यस्यापि कुक्षिः इति व्यवहारः, परन्तु प्रकृते कोशार्थः स्वीक्रियते। अथवा अस्माकम् एव युतके कश्चन तादृशः कोशविशेषः निर्मितः भवति यदि, यस्मिन् सः खड्गः अस्माभिः स्थाप्यते, तर्हि तादृशः सः खड्गः कौक्षेयः खड्गः अथवा असिः इति। अतः कुक्षि इति शब्दात् ढकञ् सति अन्यानि कार्याणि पूर्ववत् आदिवृद्धिः एयादेशः यल अलोपः कौक्ष एय कौक्षेय इति रूपं तत्र सिद्धं भवति। नैव कौक्षेयकः, यथा ढकञ् क इत्यपि अस्ति खलु, कौक्षेयकः इति रूपं सिद्धं भवति। अयं कौक्षेयकः मम असिः वर्तते इत्यादिः प्रयोगः कर्तुं शक्यः। इदानीं ग्रीवाशब्दात् अलङ्कारार्थे ढकञ् तत्र जातादिः इत्यस्मिन् अर्थे, अथवा तत्र भवः इत्यस्मिन् अर्थे कथयति। ग्रैवेयकः, तत्र कथयति ग्रीवासु भवः इति विग्रहः। ग्रीवासु अथवा ग्रीवायां, ग्रीवा अर्थात् अस्माकं कण्ठदेशगतः पृष्ठभागं यावान् भागः भवति सः ग्रीवा इति उच्यते खलु। तस्यां भवः अथवा तासु भवः कः ग्रैवेयकः। अतः ग्रीवा इति शब्दात् तत्र नाम प्रकृते ढकञ् इति प्रत्ययः भवति। सम्यक्। बहुवचने ग्रीवासु इति उक्तवान् एषः, तत्र एकवचने अपि भवितुम् अर्हति। एकः एव ग्रैवेयकः एकस्याम् एव ग्रीवायां भवेत् इति नास्ति खलु। कश्चन तस्य स्वीकृत्य कानिचन दिनानि स्वस्य कण्ठे धारयेत्, ततः परं विक्रयणं कुर्यात्, अन्यः क्रीणाति, अन्यः धरति इति किमपि एतादृशविवक्षया बहुवचनं प्रयुक्तम्। एकवचने अपि शक्यते ग्रीवायां भवः इति। अस्तु, तर्हि ग्रीवाशब्दात् ढकञ् प्रत्ययः आदिवृद्धिः। ग्रैवा ढक, ग्रैवा एयक, ग्रैव एयक, ग्रैवेयक सुप्रत्ययः सस्य ऋत्वविसर्गे सति ग्रैवेयकः इति रूपं भवति तत्र सिद्धम्। समीचीनं। ततः अग्रे तत्र एतस्मिन् सूत्रे एतावानेव विशेषः वर्तते। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं भवति नद्यादिभ्यो ढक् इति। तत्र नद्यादिभ्यः इति एकं पदं भवति, पञ्चमी विभक्तेः एकवचनं भवति, ढक् इति प्रथमान्तं भवति। सम्यक्। नदी आदिः येषां ते नद्यादयः। तर्हि शब्दश्रवणेन ज्ञायते यत् प्रकृते कश्चन नद्यादिगणः विवक्षितः वर्तते। समीचीनम्। अतः वयं नद्यादिगणम् एकवारं पश्यामः। स च गणः इत्थं भवति। तत्र शब्दाः इत्थं भवन्ति: नदी, मही, वाराणसी, श्रावस्ती, कौशाम्बी, वनकौशाम्बी, काशपरी, काशफारी, काशफरी, खादिरी, पूर्वनगरी, पाठा, माया, शाल्वदार्वा, सेतकी। पुनः एकं सूत्रमपि अस्ति, गणसूत्रं वाडवायावृषे इत्यादयः शब्दाः अस्मिन् गणे पठिताः वर्तन्ते। समीचीनं। तर्हि अर्थः कः इति चेत् नद्यादिभ्यः शब्देभ्यः ढक् प्रत्ययः भवति तत्र जातादिषु अर्थेषु। तत्र प्रयोगाः साध्यन्ते। आदौ नादेयम् इति कथयति। यतः नदीशब्दः अपि गणे वर्तते, अतः नद्यां जातः अथवा नद्यां भवः तदेव कथयति। व्याख्यात्रा न उच्यते, मूले नादेयम् इत्येव उक्तं। तर्हि नदीशब्दात् ढक् प्रत्ययः आदिवृद्धिः। नादी ढक् ए आदेशः, नादी एय
ईकारलोपः नाद् एय नादेय इति सु अं पूर्वरूपादिकं कृत्वा नादेयम् इति। अग्रे महीभूमिः, तत्र महीशब्दः अपि पठितः खलु, तस्य उदाहरणं दत्तवान्। माहेयं, मही भवति भूमिः, तस्यां जातादिः माहेयं, वयं सर्वेपि माहेयाः, भूमौ जायामहे, अतः भूमौ अस्माकम् उत्पत्तिः जायते इति, अथवा भूमौ भवाः, भूमौ जाताः वयम्, अतः। समीचीनं। नद्यादिगणे पुनः एकः शब्दः पठितः वाराणसी इति। तत्र कथयति वाराणस्यां जातादिः इति। तत्र वाराणसी इति शब्दात् तत्र ढकि सति वाराणसेयः अथवा वाराणसेयम् इति वा रूपं विशेष्यलिङ्गानुसारं साधयितुं शक्यते। सम्यक्। अन्यानि अपि तत्र रूपाणि शब्दाः वर्तन्ते, शब्दस्वरूपाणि वर्तन्ते, तानि दृष्ट्वा वयं वक्तुं शक्नुमः। मायायां जातः मायेयः, कौशम्ब्यां जातः कौशम्बेयः इति इमानि रूपाणि अपि साधयितुं शक्यन्ते। भवतु, एतावान् एव विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं भवति एवं: दक्षिणापश्चात्पुरसस्त्यक् इति। तत्र दक्षिणापश्चात्पुरसः इति पञ्चमीविभक्तेः एकवचनान्तं भवति। त्यक्, त्यक् इति प्रथमाविभक्तेः एकवचनान्तं भवति। दक्षिणा च पश्चाच्च पुरश्च, दक्षिणा पश्चात् पुरः, तस्मात् दक्षिणा पश्चात् पुरसः। पुरः इत्यत्र पुरस् इति सकारान्तः शब्दः भवति, अतः दक्षिणा पश्चात् पुरसः इत्युच्यते। समाहारद्वन्द्वः अत्र वर्तते, अतः एकवचनं श्रूयते, पञ्चमी च विभक्तिः अत्र वर्तते। समीचीनम्। ततः प्रकृते शेषे इत्यस्य अनुवर्तनं भवति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादिकमपि सर्वम् अत्र लभ्यते। सम्यक्। तर्हि कः सूत्रस्य अर्थः इति चेत्, दक्षिणा इति शब्दात्, पश्चात् इति शब्दात्, पुरस् इति शब्दात् च, त्रीणि अपि अव्ययानि इमानि भवन्ति। अस्तु, इति शब्दात् च तत्र जातादिः इत्यस्मिन् अर्थे त्यक् इति प्रत्ययः भवति। त्यकः ककारः यः सः इति संज्ञत्वात् लुप्यते, त्या इति तस्य अवशिष्यते। सम्यक्। अस्तु, तर्हि तत्र रूपं साधनीयम् अस्माभिः। प्रथमं दाक्षिणात्यः, तत्र कथयति आजन्तमव्ययमिति मूले उक्तं। दक्षिणा इति आजन्तम् अव्ययं, नाम दक्षिणा इति आच प्रत्ययान्तम् अव्ययं वर्तते। तच्च अस्माभिः तस्य विधानम् अग्रे पठिष्यते तद्धितेषु एव, तस्य सिद्धिविषये। दक्षिणादाच् इति एकं सूत्रम् अग्रे आगमिष्यति, तेन आच प्रत्ययान्तस्य अस्य अव्ययं भवति। तद्धितश्च सर्वविभक्ते इति तत्र अस्माभिः अव्ययप्रकरणे एतस्य अव्ययत्वविधानं पठितम्। अव्ययत्वं कथं, केन सूत्रेण, कीदृशः तत्र प्रत्ययः योज्यते, येन अस्य अव्ययत्वं सम्पद्यते, तत्सर्वं वयम् अग्रे पठिष्यामः। समीचीनम्। ततः तर्हि दक्षिणा अग्रे कथयति अव्ययसाहचर्यात् आजन्तं गृह्यते इति भावः। नाम अन्यानि अपि अव्ययानि एव अत्र पठितानि खलु। पश्चात् इति अव्ययं भवति, पुरः इत्यपि अव्ययं भवति, एवं खलु। पुरः इति अव्ययम् अस्ति, पुरस् इति तत्र मूलशब्दः भवति इति। पूः पुरौ पुरः, तत्र पुरशब्दस्य बहुवचनान्तः पुरः इति शब्दः, तत्तु न अव्ययं, तत्तु पुरशब्दस्य बहुवचनान्तं, तच्च
सन्धिषु अस्माभिः स्पष्टीकृतं विसर्गसन्धौ। अस्तु, प्रकृते तु पुरः इति अव्ययमेव, तर्हि पश्चात् इति तेन सह अव्ययशब्दः एव पठितः वर्तते इति कृत्वा अत्र दक्षिणाशब्दः अपि अव्ययभूतः एव स्वीकृतः साहचर्यात् इति। अव्ययसाहचर्यात्, यद्यपि दक्षिणाशब्दः इति आबन्तः शब्दः अपि भवितुम् अर्हति अव्ययभिन्नः, परन्तु सः न अत्र तु आजन्तः अर्थात् आज इति प्रत्ययान्तः एषः शब्दः वर्तते अव्ययभूतः, दक्षिणदिगर्थे एव, परन्तु तत्र अव्ययभूतः अयं शब्दः भवति। समीचीनम्। तर्हि तत्र अग्रे किं कथयति, सूत्रस्य अर्थं कथयन्नस्ति व्याख्याता। किं कथयति, दक्षिणा पश्चात् पुरुषु एभ्यः अव्ययेभ्यः जाताद्यर्थेषु त्यक् प्रत्ययः स्यादित्यर्थः। जाताद्यर्थेषु एतैः त्यक् इति प्रत्ययः विधीयते। सम्यक्। तर्हि दक्षिणा एकं तत्र रूपाणि पश्यन्तु। तर्हि दक्षिणा इति शब्दात् तदेव दक्षिणाभवः अर्थात् दक्षिणदिशि भवः इति अर्थे दक्षिणा इति अव्ययात् तत्र त्यक् प्रत्ययः कित्वात् आदिवृद्धिः दाक्षिणात्य मेलनेन दाक्षिणात्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति दाक्षिणात्यः इति। यथा वासुदेवदीक्षितमहोदयः दाक्षिणात्यः विद्वान् आसीत् अथवा यत्किमपि। पश्चात् शब्दात् त्यक् पाश्चात्यः इति। सम्यक्। पश्चात् इति पश्चिमदिगर्थे अपि उपयुज्यते। अतः पश्चाद्भवः इति विग्रहे पश्चात् शब्दात् त्यकि सति आदिवृद्धौ पाश्चात्य पाश्चात् त्य तकारद्वयस्य श्रवणं भवति। पाश्चात् त्य नाम एकः तकारः पश्चात् इति अव्ययस्य, अपरः तकारः प्रत्ययस्य, अतः पाश्चात्य सु पाश्चात्यः इति प्रयोगः भवति। एकतकारयुक्तः प्रयोगः तु अत्र असाधुः। ततः प्रकृते पौरस्त्यः इति पुरसशब्दात् त्यकि सति, पुरः इति तत्र पूर्वदिगर्थे अपि अव्ययं प्रयुज्यते। अतः पुरः भवः इति विग्रहे सति अथवा पुरो भवः इति विग्रहे सति पुरस् इति अव्ययात् त्यक् आदिवृद्धिः पौरस्त्य मेलनेन पौरस्त्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति पौरस्त्यः इति रूपः इति प्रयोगः तत्र भवति सिद्धः। समीचीनम्। ततः एतावान् एव विशेषः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं भवति तत्र कापिष्याष्फक्। पुनः पठामि, कापिष्याष्फक् इति। तत्र कापिष्याः इति पञ्चमीविभक्तेः एकवचनं भवति, ष्फक् इति प्रथमाविभक्तेः एकवचनं भवति। शेषे इत्यनुवर्तते, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादिकं सर्वमपि अत्र अनुवर्तते। तत्र कापिष्याः इत्यत्र पञ्चमी उक्ता किल। तर्हि पश्यतु, व्याख्याता कथयति कापिष्याः ष्फक् इति छेदः इति। नाम सन्धिवशात् तथा लिखितं वर्तते। तत्र कापिष्यास् ष्फक् सस्य तत्र ष्टुत्वेन षकारः, एवं खलु, स्तोष्टुनाष्टुः। अतः कापिष्याष्फक् वस्तुतः कापिष्याः इति तत्र पृथक् एकं पदं, ष्फक् इति पृथक् एकं पदं। कः अर्थः तत्र उच्यते व्याख्यात्रा, कापिशी शब्दात् ष्फक् स्यात् इत्यर्थः। कापिशी इति यः शब्दः
तस्मात् ष्फक् प्रत्ययः। कापिशी इत्यस्य कः अर्थः तत्र कथयति, कापिशी नाम देशविशेषः इति। अतः कापिशी इत्यस्मात् तत्र ष्फक् प्रत्ययः भवति। कापिशी ष्फक् ष्फकः फ इति अवशिष्यते, एवं किल। आदिवृद्धिः कापिशी पर्जन्यलक्षणप्रवृत्ति आदिवृद्धि कापिशी फ स्थाने आयन्नादेशः आयनेयीनीयः इत्यनेन फकारोत्तरवर्ती अकारः तु तथैव तिष्ठति। अतः कापिशी आयन अ भत्वात् कापिशी इत्यस्य ईकारस्य लोपः। कापिश् आयन कापिशायन सु अम्पूर्वरूपं कापिशायनं तदुक्तं मूले। कापिश्यां जातादि कापिशायनं मधु इति। मधु इति तत्र जायते, अतः कृत्वा इदं मधु कापिशायनं मधु अस्ति इति। तत्र यदि द्राक्षा भवति तर्हि सा द्राक्षा कापिशायनी इति भवति। कापिशायनी इति कस्य देशविशेषस्य, कापिशी इति कस्य देशस्य नाम इति तु तदर्थम् अस्माभिः ऐतिह्यं द्रष्टव्यम्। कपेः ईशः कपीशः नैव, अत्र इकारः ह्रस्वः अस्ति, अतः एतत् शब्दविषये ऐतिह्यं द्रष्टव्यम्। अस्तु, तर्हि स्त्रीलिङ्गे किं रूपं? कापिशायनी। कुतः? यतः तत्र सुप्रत्ययः क्षन्तव्यः। ष्फक् अस्ति षित्, अतः षिदन्तत्वात् षिद्गौरादिभ्यश्च इत्यनेन ङीष् भवति। अतः व्याख्याता कथयति कापिशायनी द्राक्षेति षित्वात् ङीष्, षित्करणं तस्य वर्तते इति कृत्वा ङीष् इति प्रत्ययो भवति इत्यर्थः। सम्यक् इति एतावान् विशेषः तत्र कापिश्या ष्फक् इति सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रम् आरभामहे। अग्रिमं सूत्रं भवति एवं, रङ्कोरमनुष्येण च इति। तत्र रङ्कोः इति पञ्चमी विभक्तेः एकवचनं भवति। एवं खलु अमनुष्ये इति सप्तमी विभक्तेः एकवचनं भवति। अणु इति प्रथमा विभक्तेः एकवचनं भवति। पुनश्च अग्रे पदं वर्तते च इति, तत्र अव्ययपदं भवति। भवतु नाम अग्रे प्रकृते किं किम् अनुवर्तते इति चेत् गतसूत्रात् ष्फक् इति स्वीक्रियते च ग्रहणेन। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि लभ्यते। मूले सूत्रार्थः सरलत्वान्नोक्तः व्याख्यात्र उच्यमानं वर्तते। किं कथयति? रङ्को रण स्यात् चात् ष्फक् इति। नाम रङ्कु इति शब्दः कश्चन देशवाचकः, तस्मात् ष्फक् प्रत्ययः भवति, अणप्रत्ययः भवति, ष्फगपि भवति इति। तत्र जातादिः इत्यादिषु अर्थेषु। अतः तत्र उदाह्रियते किं? राङ्कवो गौः, राङ्कवायणः इति तत्र कथयति व्याख्याता। राङ्कवो मनुष्य इति अत्र प्रत्युदाहरणचर्चा एतेन आरब्धा। अस्तु, वयम् उदाहरणानि साधयित्वा गच्छामः आदौ। राङ्कवो गौः, तर्हि तत्र रङ्कौ जातः अथवा रङ्कौ भवः यः गौः सः गौः राङ्कवः गौः भवति। रङ्कुः नाम कश्चन देशविशेषः। एवमेव ष्फकः पक्षे तु राङ्कवायणः इति तत्र प्रयोगः भवति। अणः पक्षे अपि रङ्कुशब्दात् अणप्रत्ययः आदिवृद्धिः राङ्कु ओर्गुणः राङ्को अवादेशः राङ्कव राङ्कव सुप्रत्ययः सस्यऋत्वे विसर्गे सति राङ्कवः इति रूपं सिद्धं भवति। रङ्कुशब्दात् ष्फक् इति प्रत्ययः तस्य फ अवशिष्यते। आदिवृद्धिः राङ्कु फ राङ्कु आयन
राङ्को आयन राङ्कव् आयन राङ्कवायन अट्कुप्वाङ्नुं व्यवायेऽपि इत्यनेन णत्वं राङ्कवायण सुप्रत्ययः सस्य ऋत्वे विसर्गे सति राङ्कवायणः इति रूपं तत्र भवति सिद्धम्। एवं किल? अस्तु, प्रत्युदाहरणविचारे व्याख्याता अवधानं कुर्वन् अस्ति, कारयन् अस्ति। राङ्कवो मनुष्य इति कथयति अग्रे। अमनुष्ये किं तत्र उक्तं खलु? रङ्कोः अमनुष्ये वाच्ये एव तत्र अण्प्रत्ययः भवति, एवं किल? अपि च ष्फक् च भवति इति। मनुष्ये तु तत्र भिन्नं रूपं भवति। मनुष्यार्थे किं रूपं भवति? राङ्कको मनुष्यः, रङ्कुदेशे जातः यः मनुष्यः सः राङ्ककः भवति इति। कथं, कः प्रत्ययः तत्र व्याख्याता स्पष्टं कुर्वन् अस्ति। कथयति अत्र मनुष्यत्वान्नष्फगणौ इति। नाम मनुष्यवाचकः अत्र शब्दः विवक्षितः वर्तते, अतः ष्फक् अण च न भवति इति। किन्तु अग्रे कथयति, किन्तु मनुष्यतस्थयोर्जातावञ्युतौ नैव तद् समग्रं सूत्रमेवं भवति। मनुष्यतत्स्थयोर्वुञ् इति अग्रे तत् सूत्रम् अस्माभिः पठिष्यते। तेन सूत्रेण अत्र वुञ् इति प्रत्ययः भवति। तत्र व्याख्याता कथयति इति वक्ष्यमाणः वुञ् इति, अग्रे वक्ष्यते। तेन अत्र वुञ् इति प्रत्ययः भवति। अकादेशः वुस्थाने युवोरनाकौ इत्यनेन अकादेशः भवति। अतः राङ्क रङ्कु वु आदिवृद्धि, राङ्कु वु अकादेशः, राङ्कु अक ओरुगुणः, राङ्को अक अवादेशः, राङ्कव् राङ्क क्षन्तव्यः, राङ्कव् अक नैव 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 राङ्क प्रकृते रङ्कुशब्दः खलु। रङ्कुशब्दात् तत्र आमामाम् अत्र कश्चन दोषः मूले जातः अस्ति। मूले राङ्कको इति दृश्यते, मम पुस्तके दोषः अस्ति। वस्तुतः राङ्कको प्रयोगः कः स्यात्? राङ्कवको इति स्यात्। अतः व्याख्यात्रा सम्यक् लिखितमस्ति, तत्र पश्यन्तु। मूले परिष्करोमि अहं। भवतामपि पुस्तके यदि दोषः अस्ति तर्हि तत्र राङ्क एतदनन्तरं तत्र वकारमपि योजयन्तु सम्यक्। राङ्कवक अन्येषु पुस्तकेषु सम्यक् एव अस्ति। अत्र मोतिलाल् बनारसीदास् प्रकाशने दोषः अस्ति। अतः राङ्कवको मनुष्य। आम्, तर्हि अस्माकं प्रक्रिया सम्यक्। राङ्को अक अवादेशः, राङ्कव् अक राङ्कवक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति राङ्कवको मनुष्यः इति रूपं तत्र सिद्धं भवति। सम्यक्। तदेव उक्तवान् अत्र मनुष्यत्वान्नष्फगणौ किन्तु मनुष्यतस्थयोर्वुञ् इति वक्ष्यमाणः वुञ् अग्रे वक्ष्यते तद् इत्यर्थः। अकादेशः राङ्कवो मनुष्य इति त्वपपाठः। नाम प्रकृते राङ्कवो मनुष्यः इति केचन कथयन्ति प्रत्युदाहरणे, तत्तु न युज्यते। सः पाठः दुष्टः पाठः अथवा अपपाठः, सिद्धान्तविरुद्धः पाठः इति। एतेन क्वचित् पाठः दृष्टः स्यात् व्याख्यात्रा, तद्विषये कथयन् अस्ति। समीचीनम्। एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति तत्र द्युप्रागपागुदक् प्रतीचो यत्, पुनः उच्यते द्युप्रागपागुदक् प्रतीचो यत् इति। तत्र प्रथमं पदं वर्तते द्युप्रागपागुदक् प्रतीचः इति। पञ्चमी विभक्तेः एकवचनान्तं तद्भवति।
एवं किल। ततश्च यत् इति प्रथमान्तं पदं भवति, एवं खलु। तर्हि तत्र प्रथमस्य पदस्य अस्माभिः विग्रहः ज्ञेयः। तत्र के शब्दाः इति चेत् द्यौश्च प्राङ्च अपाङ्च उदङ्च प्रत्यङ्च द्युप्रागपागुदक् प्रतीच् अथवा प्रतीक् इति भविष्यति, एवं किल। तस्मात् वस्तुतः प्रत्यक् इति भवेत्, द्युप्रागपागुदक् प्रत्यक् इति, परन्तु तस्य प्रकृते स्पष्टतायै प्रतीच् इति श्रवणं कृतम्। अतः नैव सम्यक् तत्र पुनः वदामि। द्यौश्च प्राङ्च अपाङ्च उदङ्च प्रत्यङ्च द्युप्रागपागुदक् प्रत्यक् इति प्रथमा विभक्तिः, सम्यक्। तस्य पञ्चमी विभक्तिः तस्मात्, कस्मात् द्युप्रागपागुदक् प्रतीचः इति पञ्चमी विभक्तिः वर्तते। समीचीनं। प्रकृते प्रत्ययः परश्च शेषे समर्थानां प्रथमाद्वा इत्यादयः एते सर्वेपि अनुवर्तन्ते। समीचीनं भवतु। ततः परं व्याख्याता किं कथयति तद् द्रक्ष्यामः। सूत्रार्थः ज्ञेयः खलु। यद्यपि सूत्रार्थः सरलः एव, एतेभ्यः शब्देभ्यः यत् प्रत्ययः तत्र जातादिः इत्येतेषु अर्थेषु, इत्यादिषु अर्थेषु। अस्तु, किं कथयति। दिव् प्राञ्च अपाञ्च उदञ्च प्रत्यञ्च एभ्यः यत् स्यात् इत्यर्थः। अर्थात् यत् प्रत्ययः तत्र जातादिः इत्यादिषु अर्थेषु। अस्तु, अग्रे किं कथयति। सूत्रे दिव उत् इत्युत्वेन निर्देशः इति। उत्वं विधाय सूत्रे दिव् इति शब्दस्य निर्देशः कृतः वर्तते। द्यु, वस्तुतः तत्र दिव् इति वकारान्तः शब्दः इत्यर्थः। तत्र उच्यते, प्रयोगः साध्यते। प्रथमः प्रयोगः दिव्यं। कथं विग्रहः। दिवि जातादिः इति अर्थः। दिवलोकः नाम अन्तरिक्षस्य कश्चन भागविशेषः द्युलोकः इत्युच्यते। पुराणवाङ्मये स्वर्गविशेषः अपि उच्यते। अस्तु, ततः दिवि जातादिः इति कश्चन तत्र अर्थः। दिव् इत्यस्मात् यत् प्रत्ययः, दिव् य दिव्य सु अं पूर्वरूपं दिव्यम् इति सिद्धम्। इदानीं द्वितीयः शब्दः कः। प्राञ्च इति शब्दः। मूले प्राक् इति यत् पठितं खलु, तत्तु प्रक्रियानिष्पन्नं पठितं। वस्तुतः मूलशब्दः तत्र कः, प्राञ्च इति। तर्हि तत्र कथं विग्रहः। तत्र प्राचीप्रदेशे जातादिः इति विग्रहः, अथवा प्राचीप्रदेशे जातादि यत् तद् भवति प्राच्यम् इति। अतः कथयति व्याख्याता, तद्धितोत्पत्तौ सुब्लुकि प्राञ्च य नाम प्राञ्च इत्यस्मात् शब्दात् तद् प्राञ्च ङि, तत् ङि इत्यस्य सुब्लुकि सति प्राञ्च य इति स्थिते तत्र अग्रे पूर्वं पठितां प्रक्रियां स्मारयति। अनिदितां हलोपधायाः ङिति इत्यनेन सूत्रेण नलोपे नाम प्राञ्च इत्यत्र यः नाम ञकारः यः श्रूयते, ञकारादपि पूर्वं तत्र नकारः वस्तुतः भवति। तस्य नकारस्य एव तत्र परसवर्णत्वादि अनुस्वारं परसवर्णं च विधाय ञकारं प्राप्नुमः। अतः तस्य ञ इति वर्णस्य अनदिताम् इति सूत्रेण लोपः भवति, प्राच् इति अवशिष्यते। ततः
प्राच्य इति प्रयोगः अस्तु अनुनासिकलोपः कृतः किम् अवशिष्टं प्राचय इति अवशिष्टम् एवं खलु। अग्रे कथयति अचः इति अकारलोपे नाम प्र अञ्च् इति वस्तुतः स्थितिः भवति। अतः प्र अञ्च् इत्यत्र यः प्र अच् इत्यत्र यः अच् धातोः यः अकारः वर्तते तस्य लोपः नाम प्रकृते धातुः भवति आदौ, ततः तद्धितक्विबादिकं क्विनादिकं कृत्वा अस्य शब्दस्य निर्माणं क्रियते। तदिदं सर्वम् अस्माभिः शब्दाधिकारे पठितं वर्तते। अचः इति अकारलोपे एवं खलु नाम प्र अच् इत्यत्र यः धातोः तस्य लोपः किमवशिष्यते प्र च चौ इत्यनेन तत्र दीर्घः भवति। चौ इति दीर्घे प्राच्यम् इति रूपं नाम प्र इत्यत्र यः विद्यमानः अकारः तस्य दीर्घः भवति प्राच्य सु पूर्वरूपं प्राच्यम् इति रूपं भवति। तदिदं सूत्रद्वयम् अचः चौ इति शब्दाधिकारे पठितं वर्तते। तत्र एवं प्रकारेण तत्र अकारादिलोपविषयः अपि तत्र विस्तरेण अस्माभिः पठितः वर्तते। अतः एषा प्रक्रिया तत्र अपि द्रष्टुं शक्या यदि अत्र पूर्णतया स्पष्टता न स्यात् तर्हि, यद्यपि व्याख्यात्र स्पष्टमेव उक्तं वर्तते भवतु। तृतीयः शब्दः कः सूत्रे एवं प्रथमः दिव्, द्वितीयः प्राञ्च, तृतीयः अपाञ्च इति किल, यस्य अपाग् इति रूपेण श्रवणं जायमानम् अस्ति मूले एवं किल। अतः तत्र अपाचिभवम् अपाच्यम् अपाचि नाम तद् दक्षिणदिश्यां यः भवति अथवा यद्भवति तद् अपाच्यम् इति उच्यते। इदमपि पूर्ववत् नाम अत्रापि प्रक्रिया पूर्ववत्। तर्हि अत्र अपाञ्च इति मूलशब्दः, तस्मात् यत् प्रत्ययः प्रकृतसूत्रेण द्युप्राग्भागप्रतीचो यत् तस्य ञकारलोपः अचः इत्यनेन अकारलोपः चौ इत्यनेन अप इत्यत्र विद्यमानस्य अकारस्य दीर्घः अपाच् इति अवशिष्यते। यति सति अपाच्य सु अपाच्यम् इति रूपं सिद्धं भवति। एवमेव अग्रे उदीच्यं नाम अग्रिमः शब्दः कः वर्तते मूले पश्यन्तु उदीच्। तत्र कथं विग्रहः उदीचि भवम् उदीच्यम् इति एवं खलु। अत्रापि उद् उपसर्ग तत्र तदेव कथयति अत्र उद ईत् इति ईत्वम् इति विशेषः। अत्रापि उद् उपसर्गपूर्वकः तदेव अञ्चधातुः तस्य अनुनासिकलोपः उद् अच् इत्यवस्थायाम् उद ईत् इत्यनेन अच् इत्यस्य अञ्च इत्यस्य अकारलोपः भवति। उद इत्यत्र यः अकारः वर्तते तस्य ईत् इति आदेशः। अतः उद् ई एवं खलु। तत्र नैव अत्र यप्रत्ययः भवति खलु आदौ उद् अच् उद् इत्यत्र तु अकारः न भवति खलु कदापि, सः तु दकारान्तः। अस्तु तर्हि उद् अच् इत्यवस्थायाम् उद ईत् इत्यनेन अच् इत्यस्य नाम अच् धातोः अथवा तस्य शब्दविशेषस्य यः अकारः वर्तते तस्य ईदादेशः भवति। इदमपि पूर्वं पठितं वर्तते। अतः उद् ईच् उदीच्य एवं खलु। सु पूर्वरूपादिकं विधाय उदीच्यम् इति रूपं भवति तत्र सिद्धं। सम्यक्। ततः अग्रिमं रूपं प्रतीच्यम् इति। तत्र प्रति पूर्वकात् तत्र अच् इति भवति। तत्र विग्रहः कथं प्रतीचि भवं प्रतीच्यम् इति कथयति प्राच्यवद्रूपम् इति। तदेव प्रकृते प्रति अच् यत्।
वस्तुतः प्रतीच्य इति शब्दः, परन्तु तत्र दीर्घः कथम् आगतः तदेव। अचः इत्यनेन अकारस्य लोपः, प्रति इत्यस्य इकारस्य दीर्घः, प्रतीच्य इति रूपं सिद्ध्यति। नाम यथा प्राच्यरूपं साधितं तद्वदेव इदमपि। तत्र प्र इत्यस्य अकारस्य दीर्घः क्रियते स्म, प्रकृते प्रति इत्यस्य इकारस्य दीर्घः करिष्यते, तावदेव। प्रतीच्य इति रूपं सिद्धं भवति। अतः तत्र प्रतीचिभवं प्रतीच्यम्, उदीचिभवम् उदीच्यम्, अपाचिभवम् अपाच्यं, प्राचिभवं प्राच्यम् इति मया व्युत्क्रमेण उक्तं। वयं क्रमेणापि वक्तुं शक्नुमः। अपाचिभवम् अपाच्यं, प्राचिभवं प्राच्यम्, अपाचिभवं तत्र अपाच्यम्, उदीचिभवम् उदीच्यं, प्रतीचिभवं प्रतीच्यम्, एवं खलु। तर्हि प्राग्देशे पूर्वदेशे यः भवति सः तत् प्राच्यम् अथवा प्राच्यः सः। दक्षिणदिशि यः भवति सः अपाच्यः। उत्तरदिशि यः भवति सः उदीच्यः। प्राग्दिशि यः पश्चिमदिशि यः भवति सः प्रतीच्यः, किल। एवं रीत्या अत्र विशेषः एतेषां शब्दानाम् इह ज्ञेयः, खलु। इति एतावान् विषयः द्युप्रागपागुदक्प्रतीचो यति इति सूत्रगतः अस्माभिः ज्ञातः। अधुना अत्र वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं च सूत्रं भवति एवम्। आम्, कन्थायाष्ठक् इति। तत्र कन्थायाः इति पञ्चमी विभक्तेः एकवचनं भवति। कन्था इति आकारान्तस्य शब्दस्य स्त्रीलिङ्गे ठक् इति प्रथमान्तं भवति। सम्यक् सूत्रार्थः स्पष्टः। प्रकृते शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति अनुवर्तते। तत्र जातादिः इत्यादिषु अर्थेषु कन्थाशब्दात् शैशिकः ठक् प्रत्ययः भवति इति अर्थः। समीचीनं। तर्हि का एषा कन्था इति खलु जिज्ञासा जायते। तत्र उच्यते, व्याख्यात्रा किमुच्यते पश्यन्तु। तिर्यक्स्यूतबहुवस्त्रखण्डसमूहः कन्था। किल। नाम केचन तु देशविशेषः अस्ति कश्चन, तस्य नाम कन्था इति कथयन्ति। केचन तु पश्यतु, तिर्यक्स्यूतबहुवस्त्रखण्डसमूहः, नाम तिर्यक्रूपेण स्यूतः वर्तते यः बहूनां वस्त्राणां खण्डानां समूहविशेषः, सः कन्था इति उच्यते। हिन्दीभाषायां गुदडी इति अपि कथयन्ति। क्वचित् पञ्जाब् इत्यादिषु लीडे अथवा लीडा इत्यपि कथयन्ति। अग्रे उच्यते देशविशेषः इत्यन्ये। अयं देशविशेषः इति केचन कथयन्ति। तिर्यक् स्यूत् बहुवस्त्रखण्डसमूहः इत्यत्र तिर्यक् स्यूतशब्दः नाम आङ्ग्ले उच्यते खलु बेग् इति, तस्मिन् अर्थे अपि वयं प्रयुञ्ज्महे। परन्तु प्रकृते कः अर्थः गृहीतः स्यात् व्याख्यात्रा, तदर्थं तु कोशः द्रष्टव्यः, अथवा तत्तद् भाषायां विद्यमानाः कोशाः कन्थाशब्दस्य अर्थार्थं द्रष्टव्याः। ततः अत्र व्याख्यात्रा यदुच्यमानं वर्तते तस्य स्पष्टता अर्हति भवितुम्। एवं खलु। देशविशेषः इति अन्ये केचन कथयन्ति। अतः कन्था इति शब्दात् प्रकृते ठक् प्रत्ययः, कन्था ठक् आदिवृद्धिः कित्वात् कान्था ठ इकादेशः, कान्था इक, एवं किल। ततः
कान्थ इत्यत्र विद्यमानस्य आकारस्य यस्य चेत्यनेन लुक् कान्थ इक कान्थिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति कान्थिकः इति रूपं सिद्ध्यति वा न वा। देशविशेषः इत्यन्ये इति तु उक्तमेव, तावदेव अस्मिन् सूत्रे एतावान् विशेषः। अग्रे गच्छामः। अग्रिमं सूत्रं वर्तते वर्णं वुक् इति। वर्णो समीपेति। अस्तु, आदौ पदच्छेदं पश्यामः। वर्णौ, वर्णो इति शब्दस्य नदीवाचकः शब्दः वर्णो कस्मिंश्चित् गणे पूर्वं पठितः अयं शब्दः, एवं किल। सप्तमी विभक्तेः एकवचनं भवति वर्णो इति शब्दस्य। वुक् इति प्रथमान्तं। कन्थायाष्ठक् इत्यस्मात् सूत्रात् कन्थायाः इति अनुवर्तते। ततः शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादिकमपि सर्वं प्रकृते अनुवर्तते, एवं किल। तर्हि सूत्रस्य अर्थः कः? तत्र वक्ष्यते, अग्रे वक्ष्यते, आदौ कथयति। व्याख्यातारं पश्यन्तु। वर्णुर्नाम सिन्धुनदः, सिन्धुनदविशेषः वर्णुः इत्युच्यते। उदीच्यां दिशि भारतस्य सिन्धुनदः प्रसिद्धः अथवा सिन्धुः इत्याख्या नदी प्रसिद्धा। तस्याः अदूरभवः इत्यर्थे स्वास्त्वादिभ्य अणः इति नाम स्वास्त्वादिभ्योण् इत्यनेन यः अण् विधीयते तस्य जनपदे लुप् इति लुप्, नाम वर्णुशब्दस्य सिद्धिं कथयन्नस्ति। स्वास्त्वादिगणे अयं शब्दः पठितः आसीत् इति लुप्। तथा च वर्णुसमीपदेशः वर्णुः इति, नाम चातुरर्थिकः अत्र अण् भवति स्वास्त्वादिभ्योण् इत्यनेन तस्य लुप्। अतः लुपियुक्तवद्व्यक्तिवचन इत्यादिकं सर्वं दृष्ट्वा तत्र वर्णुसमीपस्थः देशः वर्णुः इति भवति। सम्यक् कथयति। तस्मिन् या कन्था, नाम तत्र सप्तमी अस्ति खलु वर्णौ इति, नाम तस्मिन् या कन्था तद्वाचकात् वुक् प्रत्ययः भवति इति सूत्रस्य अर्थः। मूले किं कथयति? वर्णुसमीपदेशः वर्णुः इति। कुतः अयम् अर्थः लब्धः? चातुरार्थिक अण अयम् अर्थः लब्धः, चातुरार्थिकेन अण अयम् अर्थः लब्धः। अग्रे तद्विषयार्थवाचिकन्थाशब्दात् वुक् स्यात् इति, एवं किल। नाम वर्णुसमीपदेशः वर्णुः तद्विषयार्थवाचि कन्थाशब्दात् वुक् स्यात् इति। तस्य वर्णोः अर्थे कन्था शब्दः यदा प्रयुक्तः भवति तादृशकन्थाशब्दात् वुक् इति प्रत्ययः भवति इत्यर्थः, एवं खलु। अथवा वर्णुदेशविषयवाचित्वं यदा कन्थाप्रातिपदिकस्य भवति तदा कन्थाप्रातिपदिकात् शैशिके अर्थे वुक् प्रत्ययः भवति, एवं किल। न, एवं न। वर्णुदेशविशेषः यदा गम्यमानः भवति काभ्यां प्रकृतिप्रत्ययसमुदायेन अथवा प्रकृतिप्रत्ययाभ्याम् अर्थात् कन्थाशब्दात् वुकि सति तत्र वर्णुदेशविशेषः अपि यदि गृह्यमाणः भवति, वर्णुदेशस्य विषयः कश्चन यदि उच्यमानः भवति तदा कन्थाशब्दात् वुक् प्रत्ययः भवति इति उच्यते। तदेव नाम वर्णुसमीपदेशः वर्णुः तस्मिन् अर्थात् तस्मिन् वर्णोः अर्थे कन्थाशब्दात् वुक् प्रत्ययः भवति। स्पष्टतया सरलतया च व्याख्यात्रा उक्तं वर्तते। मूलस्य अभिप्रायः व्याख्यात्रा सरलतया उक्तः, नाम तद्विषयार्थवाचि
कन्थाशब्दात् नाम तद् विषयार्थवाचकः यः कन्थाशब्दः वर्तते। किं विषयार्थवाचकः? वर्णुविषयार्थवाचकः। वर्णुः कः? वर्णुसमीपदेशः वरुणः, वर्णुः इति। एवं खलु? तर्हि तस्मात् वुक् प्रत्ययः भवति। उदाहरणं साध्यते कान्थकं। कन्थाशब्दात् वुक्, तस्य वुकः तत्र अकादेशः, एवं किल? युवोरनाकौ इत्यनेन तथा कन्थ अक आदिवृद्धिः, कान्था अक भसञ्जत्वात् आकारस्य लोपः, कान्थ अक कान्थक सुप्रत्ययः अं पूर्वरूपं कान्थकम् इति रूपं सिद्ध्यति। खलु? तत्र काव्यस्य एकम् उदाहरणं दत्तं। काव्यस्य पद्यस्य एकं रूपमेव उपात्तं। किं? यथा हि जातं हिमवत्सु कान्थकम् इत्युक्तं किल? हिमवत्सु कान्थकं, तर्हि तत्र काव्यस्य कश्चन प्रयोगः अस्माभिः तु कान्थकम् इति रूपम् अत्र साधनीयम्। अतः एतावान् विशेषः अस्मिन् सूत्रे भवति। अत्रैव एतत् समाप्त्या सहैव अस्य पाठस्यापि उपसंहरणं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु शैक्षिकप्रकरणस्यास्य तृतीयः पाठः एषः सम्पन्नताम् अगात्। नमः सर्वेभ्यः श्रोतृभ्यः।